अथ 44 सर्गः। विलपन्तीम् तथा ताम् तु कौसल्याम् प्रमदोत्तमाम् इदम् धर्मे स्थिता धर्म्यम् सुमित्रा वाक्यमब्रवीत्। तवार्ये सद्गुणैर्युक्तः स पुत्रः पुरुषोत्तमः। किम् ते विलपितेनैवम् कृपणम् रुदितेन वा। यस्तवार्ये गतः पुत्रस्त्यक्त्वा राज्यम् महाबलः। साधु कुर्वन्महात्मानम् पितरम् सत्यवादिनम् शिष्टैराचरिते सम्यक् शश्वत्प्रेत्य फलोदये। रामो धर्मे स्थितः श्रेष्ठो न स शोच्यः कदाचन। वर्तते चोत्तमाम् वृत्तिम् लक्ष्मणोऽस्मिन् सदा नघः। दयावान् सर्वभूतेषु लाभस्तस्य महात्मनः। अरण्यवासे यद्दुःखम् जानन्त्येव सुखोचिता। अनुगच्छति वैदेही धर्मात्मानम् तवात्मजम्। कीर्तिभूताम् पताकाम् यो लोके भ्रमयति प्रभुः। धर्मः सत्यव्रतपरः किम् न प्राप्तस्तवात्मजः। व्यक्तम् रामस्य विज्ञाय शौचम् माहात्म्यमुत्तमम्। न गात्रमंशभिः सूर्यः सन्तापयितुमर्हति। शिवः सर्वेषु कालेषु काननेभ्यो विनिःसृतः। राघवम् युक्तशीतोष्णः सेविष्यति सुखोऽनिलः। शयानमनघम् रात्रौ पितेवाभिपरिष्वजन्। धर्मघ्नः संस्पृशन् शीतश्चन्द्रमाह्लादयिष्यति। ददौ चास्त्राणि दिव्यानि यस्मै ब्रह्मा महौजसे। दानवेन्द्रम् हतम् दृष्ट्वा तिमिध्वजसुतम् रणे। सशूरः पुरुषव्याघ्रः स्वबाहुबलमाश्रितः। असन्त्रस्तो ह्यरण्येऽसौ वेश्मनीव निवत्स्यते। यस्येषु पथमासाद्य विनाशम् यान्ति शत्रवः। कथम् न पृथिवी तस्य शासने स्थातुमर्हति। या श्रीः शौर्यम् च रामस्य या च कल्याणसत्त्वता। निवृत्तारण्यवासस्त्वम् क्षिप्रम् राज्यमवाप्स्यति। सूर्यस्यापि भवेत् सूर्यो ह्यग्नेरग्निः प्रभोः प्रभुः। श्रिया श्रीश्च भवेदग्र्या कीर्त्याः कीर्तिः क्षमा क्षमा। दैवतम् देवतानाम् च भूतानाम् भूतसत्तमः। तस्य के ह्यगुणादेवि वने वाप्यथवा पुरे। पृथिव्या सह वैदेह्या श्रिया च पुरुषर्षभः। क्षिप्रम् तिसृभिरेताभिः सह रामोऽभिषेक्ष्यते। दुःखजम् विसृजत्यश्रुनिष्क्रामन्तमुदीक्ष्ययम्। अयोध्यायाम् जनः सर्वः शोकवेगसमाहतः। कुशचीरधरम् वीरम् गच्छन्तमपराजितम्। सीतेवानुगता लक्ष्मीस्तस्य किम् नाम दुर्लभम्। धनुर्ग्रहवरो यस्य बाणखड्गास्त्रभृत्स्वयम्। लक्ष्मणो व्रजति ह्यग्रे तस्य किम् नाम दुर्लभम्। निवृत्तवनवासन्तम् द्रष्टासि पुनरागतम्। जहि शोकम् च मोहम् च देवि सत्यम् ब्रवीमि ते। शिरसा चरणावेतौ वन्दमानमनिन्दिते। पुनर्द्रक्ष्यसि कल्याणि पुत्रम् चन्द्रमिवोदितम्। पुनः प्रविष्टम् दृष्ट्वा तमभिषिक्तम् महाश्रियम्। समुत्स्रक्ष्यसि नेत्राभ्याम् शीघ्रमानन्दजम् जलम्। मा शोको देवि दुःखम् वा न रामे दृश्यते शिवम्। क्षिप्रम् द्रक्ष्यसि पुत्रम् त्वम् ससीतम् सह लक्ष्मणम्। त्वया शेषो जनश्चायम् समाश्वास्यो यतो नखे। किमिदानीमिदम् देवि करोषि हृदि विक्लवम्। नार्हा त्वम् शोचितुम् देवि यस्यास्ते राघवः सुतः। न हि रामात्परो लोके विद्यते सत्पथे स्थितः। अभिवादयमानम् तम् दृष्ट्वा ससुहृदम् सुतम्। मुदाश्रुमोक्ष्यसे क्षिप्रम् मेघरेखेव वार्षिकी। पुत्रस्ते वरदः क्षिप्रमयोध्याम् पुनरागतः। कराभ्याम् मृदुपीनाभ्याम् चरणौ पीडयिष्यति। अभिवाद्य नमस्यन्तम् शूरम् ससुहृदम् सुतम्। मुदास्रैः प्रोक्षसे पुत्रम् मेघराजरिवाचलम्। आश्वासयन्ती विविधैश्च वाक्यैर्वाक्योपचारे कुशलानवद्या। रामस्य ताम् मातरमेव मुक्त्वा देवी सुमित्रा विरराम राम।
निशम्य तल्लक्ष्मणमातृवाक्यम् रामस्य मातुर्नरदेवपत्न्याः सद्यः शरीरे विननाशशोकः शरद्गतो मेघ इवाल्पतो यः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 44 सर्गः।